ॐ विश्वानि देव सवितर्तुरितानि परासुव यद्भद्रं तन्न आसुव वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहरदिवन्तोऽष्टुय्यमानोऽप्यवनो विभुर्विजयते तराम् पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः नमः पाणिनिपात्याय न पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः अस्माभिः गते पाठे यद् पठितं तद् एकवारं स्मरामः वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः प्रकरणस्यास्य अस्माकं कर्णे आम् विंशः पाठः गतपाठः प्रवृत्तः अभूत् अस्मिन् विंशे पाठे सर्वादौ अस्माभिः सूत्रं पठितं शिल्पिनि शुन् इति क्रियाकौशलं शिल्पं भवति तद्वत् कर्तरि शुन् प्रत्ययो भवति इति सूत्रस्य अर्थः पठितः नृतिखनिरञ्जिभ्यः एव अ, एतत् एषः शुन् इति प्रत्ययः भवति इति वार्तिककारेण उक्तम् नर्तकः नर्तकी खनकः खनकी इति रूपाणि साधितानि ततः रञ्जधातोः सन्दर्भे तु तत्रोक्तं यत् असि अकि अनेच रञ्जेर्न लोपो वाच्यः इति ततः रजकः रजकी इति उदाहरणद्वयं साधितं भाष्यमते तु तत्र नृतिखनिभ्यामेव शुन् इत्युक्तम् रञ्जेस्तु कुन् शिल्पि संज्ञयोः इति उणादिसूत्रेण कुन् इति प्रत्ययो भवति इत्युक्तम् ततः टापि सति रजिका इति रूपमपि जायते पुंयोगे तु रजकी इति तत्र प्रसिद्धान्तम् अस्माभिः सर्वोऽपि विमर्शः अत्र कृतः ततः गस्थकन् इति सूत्रं पठितं गायतेः थकन् स्यात् शिल्पिनि कर्तरि गाथकः इति तत्र उदाहरणं साधितम् अनुच्च इति सूत्रं न हा गस्थकन् इति तु पठितं खलु सत्यं सत्यं हा ण्युट् च इत्यपि पठितं गायनः इति रूपं साधितं टित्वाद् गायने इति भवति इत्यपि साधितं सत्यम् एतावन्ति सूत्राणि अस्माभिः गते पाठे पठितानि अभूवन् अयं तत्र विंशः पाठः कृदन्तप्रकरणस्य अस्माकं क्रमे प्रवृत्तः अभूत् अधुना तावत् अस्मत्क्रमे एकविंशः पाठः पूर्वकृदन्तप्रकरणस्य आरब्धो भवति मान्यः आम् तत्र अग्रिमं सूत्रम् अधुना पठनीयमस्ति तदस्ति हश्च व्रीहिकालयोः इति तत्र सूत्रस्य पदच्छेदं यदि पश्यामः हः इति प्रथमं पदं भवति ह इति पञ्चम्यन्तस्य क्षन्तव्यं ह इति हलन्तस्य पञ्चमी विभक्तेः एकवचनम् इदं पदं भवति हः इति
च इति अव्ययपदं भवति। व्रीहिकालयोः इति तत्र सप्तमी विभक्तेः द्विवचनान्तं भवति। सूत्रस्य अर्थः उच्यते हाको हाङश्च ण्युट् स्यात् व्रीहौ काले च कर्तरि। अयं सूत्रार्थः कुतः लब्धः इति चेत् ण्युट् च इति गतसूत्रात् प्रकृते ण्युट् इति अनुवर्तते। अपि च धातोः प्रत्ययः परश्च एते त्रयः अधिकाराः अत्र सम्बध्यन्ते। अन्यत् तु सर्वं सूत्रे एव अस्ति। अपि च व्रीहिकालयोः इत्यत्र या सप्तमी अस्ति सा सप्तमी परनिमित्तसप्तमी नास्ति, विषयसप्तमी अस्ति। नाम अनयोः अर्थयोः गम्यमानयोः व्रीह्यर्थे कालार्थे च गम्यमाने इति अस्ति। समीचीनं। तर्हि ततः आम् हाको हानश्च पश्यन्तु। हाक् किम् अस्ति, हाङ् इत्येतच्च किम् अस्ति इति चेत् तत्र ओहाक् त्यागे इति कश्चन धातुः भवति। ओहाङ् गतौ इति च कश्चन धातुः भवति। ओहाक् त्यागे इति धातुः जुहोत्यादिगणीयः भवति। अपि च ओहाङ् त्यागे इत्येषः धातुः अपि जुहोत्यादिगणीयः भवति। एकवारम् अनयोः धातोः इतोपि परिचयं प्राप्नुमः। पश्यन्तु। हाक् इत्येव यदि तत्र टङ्कयामः तर्हि अपि दर्शयति, न दर्शयति तर्हि जहाति इति टङ्कयामि। पश्यन्तु। ओ हाक् त्यागे हा इत्येव अस्ति, जुहोत्यादिगणीयः अस्ति। धातोः स्वरूपं दृष्ट्वा एव ज्ञायते। जहाति जहित जहीतः जहति एवं रूपाणि अस्य भवन्ति। अ, जिहीते अत्र पश्य ओ हाङ् इति अस्ति खलु, ओ हाङ् एषः ङित् अस्ति, यत् ङित्वात् अस्य आत्मने अस्मात् आत्मनेपदप्रत्ययः एव भवति। पश्यन्तु अत्र रूपाणि किञ्चित् भिन्नानि भवन्ति। जिहीते जिहात्, जिहाते जिहते, जिहीषे जिहाते जिहीत्, जिहीध्वे, जिहे जिहीवहे जिहीमहे इत्यादीनि रूपाणि भवन्ति। अधुना हा, हा, तत्र आगच्छामः, प्रकृतम् अनुसरामः। हाको हानश्च नाम ओहाक् त्यागे इति धातोः ओहाङ् गतौ इति धातोः च यतः हा एतस्य पञ्चम्यन्तं भवति किम्, हः। अतः प्रकृते सर्वविधस्यापि हा धातोः ग्रहणं भविष्यति। अर्थात् सर्वविधस्य नाम सः कित्वा भवतु ओहाक् इति, सः ङित्वा भवतु ओहाङ् इति। तयोः द्वयोः अपि अत्र ग्रहणं भविष्यति। अतः प्रकृते ओहाक् इत्यपि त्यागार्थकः अपि गृहीतः भवति, ओहाङ् इति गत्यर्थकः अपि गृहीतः भवति। यत् उभयोः हा इत्येव अवशिष्यते, तस्यैव च पञ्चम्यन्तम् अत्र वर्तते। अतः अभ्यमण्यूट् भवति व्रीहौ काले च कर्तरि। नाम कर्ता यदा व्रीहिः, व्रीहिः नाम धान्यविशेषः,
काले, कालः नाम समयः। कालः यदा कर्ता भवति अथवा कर्तृत्वेन विवक्षितः भवति, व्रीहिः च यदा कर्तृत्वेन विवक्षितः भवति, तदा आभ्यां धातुभ्याम् ण्युट् इति प्रत्ययः भवति अनयोः अर्थयोः, व्रीहिकालयोः इति अस्य सूत्रस्य अर्थो भवति। ततः उदाहरणं पश्यामः। जहात्युदकम् इति हायनो व्रीहिः। व्रीहिः कीदृशः भवति? हायनः भवति। हा धातोः णिट् प्रत्ययः। हा णिटः यु अवशिष्यते। स च टित् अपि अस्ति, णित् अपि अस्ति। णित् अस्ति इति कारणतः तत्र आदौ तु यु स्थाने किं भवति? अनादेशः भवति। पुनश्च एषः णित् अस्ति इति कारणतः आतो युक्तिन् कृतोः इत्यनेन सूत्रेण युगागमः भवति। युगः य इति अवशिष्यते। हा य अन, हा यन। तथा विभक्तिकार्ये कृते हा यनः इति रूपम् अत्र सिद्धं भवति। कोऽर्थः? नाम व्रीहिः, नाम व्रीहिः अत्र कर्ता अस्ति। कस्याः क्रियायाः कर्ता अस्ति? त्यागक्रियायाः कर्ता अस्ति। जहाति नाम त्यजति, ओहाक् त्यागेति धातुः अस्ति खलु। जहाति उदकं नाम, पश्यन्तु, भवन्तः अपि किञ्चित् कदाचित् श्रुतवन्तः स्युः एव, अथवा कृषिक्रिया कदाचित् क्वापि दृष्टा स्यात् यदि, तर्हि कृषकाः यदा वृक्षारोपणं कुर्वन्ति क्षेत्रे, अ, कश्चन व्रीहिः तु षष्टिधान्यम् इत्यपि उच्यते। किमर्थं षष्टिधान्यम् इत्युच्यते? यतः षष्ट्यां दिवसेषु, विदिन् 60 days, तत् सिद्धं भवति क्षेत्रे। परन्तु कश्चन व्रीहिः यदा सिद्धः जातः भवति, पक्वः, इदानीं तस्य कर्तनं करणीयं, तस्य व्रीहेः आवरणं पृथक् कर्तुम्, आवरणात् धान्यं स्वीकर्तुं कालः आगतः अस्ति इति यदा पश्यामः, धान्यं कर्तयामः। अधुना तु यन्त्राणि आरब्धानि सन्ति, यन्त्रमेव कर्तयति, यन्त्रमेव स्थूलांशम् आवरणरूपं पृथक् करोति, धान्यरूपं, तण्डुलरूपं पृथक् प्रापयति। तत्र यदा व्रीहिः सिद्धः भवति, तदा वयं तस्य मूले उदकं स्थापयामः चेदपि, नाम जलं स्थापयामः चेदपि, व्रीहिः जलं न स्वीकरोति। व्रीहेः यः क्षुपः भवति, सस्यं यद् भवति, तत् जलं न स्वीकरोति, जलं त्यजति। अ, अतएव जलं त्यजति, जलं न स्वीकरोति इति कारणादेव तत् क्रमेण व्रीहिसस्यानि शुष्कानि अपि जायन्ते। तस्य एकं वयः भवति, आयुः भवति। तावत् कालपर्यन्तमेव क्षेत्रे तत् हरितावस्थायां भवति, जलस्य स्वीकारं च करोति, तावत् पर्यन्तं करोति यावत् पर्यन्तं बीजं तस्मिन् सिद्धं न भवेत्, परिपक्वं न भवेत्। कस्मिंश्चित् समये यदा बीजं यदा सिद्धं भवति, परिपक्वं भवति, धान्यरूपं गृहीतवत् भवति, तदा सः व्रीहिः अथवा व्रीहिक्षुपः जलं न स्वीकरोति, त्यजति, मह्यम् इदानीं जलं नापेक्षितम्। अतः तादृशः व्रीहिः यदा तादृशीम् अवस्थां प्राप्तवान् भवति क्षेत्रे, तर्हि सः व्रीहिः हायनः व्रीहिः इत्युच्यते। समीचीनम् इति एकम् उदाहरणमस्ति।
अपरम् उदाहरणं पश्यन्तु। जहाति भावान् इति हायनो वर्षम्, कालार्थे अपि अस्ति इत्युक्तं खलु। जहाति नाम तद् त्यजति। भावान्, भावान् अर्थात पदार्थान्। इति वर्षमपि हायनः भवति। हायन शब्दः पुल्लिङ्गे अस्ति, प्रसिद्धः वर्षार्थे। वर्ष शब्दस्तु नपुंसकलिङ्गे अपि अस्ति। संवत्सरः इति भावः, एकवर्षात्मकः कालः इति भावः, 1 इयर् इति यद् वयं वदामः। जहाति भावान्, भावान् नाम तत्र भावः एतस्य बहवः अर्थाः भवितुमर्हन्ति। भाव एतस्य क्रिया इत्यपि अर्थः भवति, अपि च पदार्थः इत्यपि अर्थः भवति। क्रियार्थः अत्र स्वीक्रियते चेत् नाम अस्य संवत्सरस्य क्रियाः इदानीं समाप्ताः भवन्ति, तासां क्रियाणाम् इदानीं त्यागः भवति, इदानीम् अग्रिमसंवत्सरस्य नूतनाः नूतनतया क्रियाः याः सन्ति ताः आरप्स्यन्ते, तासाम् आरम्भः भविष्यति, तानि कर्माणि इदानीम् आरब्धानि भविष्यन्ति। एतादृशी विवक्षा अत्र क्रियते। अतः वर्षस्यापि नाम हायनः इति भवति। अत्र रूपसिद्धिः तु पूर्वदेव अस्ति। सम्यक्। ततः अग्रे कथयति, जिहीते प्राप्नोति इति वा। तत्र ओह् नाम अत्र कथनस्य अभिप्रायः एषः अस्ति महोदयस्य, यत् यथास्माभिः हाक् ओहाक् इति धातोः हायनशब्दः व्रीह्यर्थे साधितः, हायनशब्दः वर्षार्थे च साधितः, तथैव ओहाङ् इति धातोः अपि हायनशब्दस्य सिद्धिः भवितुम् अर्हति इति। यथा जिहीते, मया अधुनैव सूत्रपरिचयवेलायां धातुद्वयस्यापि परिचयः कृतः खलु। समाने एव गणे धातुद्वयमपि अस्ति, अर्थभेदः अस्ति, तत्र त्यागार्थः अस्ति, प्रकृते तु गद्यर्थ। प्रकृते तु गत्यर्थकः अस्ति। तर्हि जिहीते नाम गतिं करोति, एषः व्रीह्यर्थे अपि भवितुमर्हति। कथम्? उदकस्य त्यागः अपि एका गतिः एव अस्ति खलु। उदकस्य त्यागः अपि एका गतिः एव अस्ति। अतः त्यागरूपिणीं गतिं करोति इत्यर्थे हायनः व्रीहिः अपि भवितुमर्हति, ओहाङ् इति धातोः अपि सिद्धिः भवितुमर्हति। अपि च गतिः प्राप्तिः अपि भवति। तर्हि संवत्सरार्थे प्राप्नोति भावान् इत्यपि अर्थः भवितुमर्हति। गतसंवत्सरस्य क्रियाः त्यक्ताः, अस्य संवत्सरस्य क्रियाः प्राप्नोति अधुना। एषः हायनः, अग्रिमं नूतनं वर्षं चैत्रशुक्लप्रतिपत्तः आरभ्यते यत् तत्। अतः तत्र उभयथा नाम धातुद्वयं स्वीकृत्य विना ओहाक् धातुम् ओहाङ् धातुम् इति धातुद्वयं स्वीकृत्यापि प्रकृते समन्वयनं भवितुम् अर्हति इति तत्र एतया पङ्क्त्या वक्तुकामः अस्ति ग्रन्थकारः अत्र मन्यः। समीचीनम्। अवगतं वा एतत् सूत्रम्? आम् आचार्य, आम्। तर्हि अग्रे गच्छामः। आं महोदय, किञ्चित् अस्तु शृणोमि। अस्तु अस्तु। विलम्बेन आगतवती, क्षन्तव्यः। चिन्ता नास्ति। मन्यः।
तर्हि अग्रिमं सूत्रं पश्यामः अत्र। अग्रे सूत्रमस्ति पृसृल्वस्समभिहारे वुन् इति। अत्र पृसृल्वः पृसृल्वः इति एकं पदं भवति। वस्तुतः एतत् प्रथमविभक्तेः बहुवचनान्तमस्ति, परन्तु एषा प्रथमा पञ्चम्यर्थे प्रयुक्ता अस्ति व्यत्ययेन इति अस्ति अत्र विशेषः। किमर्थं तादृशः अर्थः अपेक्षितः इति अग्रे स्पष्टीभविष्यति। परन्तु अत्र मतान्तरमपि अस्ति। सुल्वः बालमनोरमाकारः तु अन्यत् किमपि कथयति, पश्यन्तु। कुत्र ऋ सृ लु येषां समाहारद्वन्द्वात् पञ्चमी। तर्हि एकः विषयः अस्ति। यदा समाहारद्वन्द्वः क्रियते खलु अत्र, तर्हि ऋ सृलु अथ समाहारद्वन्द्वे एकत्वमेव भवति, नपुंसकलिङ्गता च भवति। समीचीनम्। तर्हि नपुंसकलिङ्गता यदा भविष्यति तर्हि ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन लू एतस्य ह्रस्वः भविष्यति, पृसृलु इति भविष्यति। ह्रस्व उकारान्तः एषः शब्दः यदि सम्पन्नः तर्हि तु वस्तुशब्दवत् रूपं भवेत्। वस्तुशब्दस्य पञ्चमी विभक्तेः एकवचनं किं भवति? वस्तुनः इति। किं भवति? वस्तुनः। तथा चेत् प्रकृते पदं कथं प्रयोक्तव्यम्? पृसृलुनः। किं प्रयोक्तव्यम्? पृसृलुनः। एवं खलु। तत्त्वबोधिनीकारेण अत्र किमपि उक्तं वा? तत्त्वबोधिनीकारेण यस्, पूर्वं यद् मया उक्तं तत् अस्ति। पश्यन्तु, यथा एवं सिद्धिः न जायमाना अस्ति खलु। अत्र पृसृलुनः इति वक्तव्यम् यदि समाहारद्वन्द्वात् पञ्चमीं कथयति एषः। अहं तत्त्वबोधिनीं दर्शयितुम् इच्छामि। पश्यन्तु, गतपृष्ठे अस्ति, तत्र पश्यन्तु। अत्र पश्यन्तु, पञ्चमी स्थाने व्यत्ययेन जस्, यस्, अर्थात् प्रथमाविभक्तिः अस्ति एषा। पृसृल्वः, पृसृल्वः। सुलु इति शब्दः अस्ति खलु एकः, सम्यक्तया लुनाति इति। सुलुः, सुल्वौ, सुल्वः, एवं रूपाणि भवन्ति। क्षणमेकं दर्शयामि। शब्दपाठे यदि स्यात् अत्र, तर्हि सुलु अस्ति वा? अस्ति अस्ति अस्ति। उकारान्त पुल्लिङ्ग। अत्र पश्य, सुल्वः, सुलुः, सुल्वौ, सुल्वः, जसि सुल्वः इति रूपं भवति। अतः वस्तुतः एषा क्षम्यतां, प्रथमा एव अस्ति, पञ्चमी स्थाने। परन्तु एषा प्रथमा, नाम जस्, जस् प्रथमा विभक्तेः एव एकः प्रत्ययः अस्ति खलु। परन्तु एषा प्रथमा, तत्र पञ्चम्यर्थे अस्ति व्यत्ययेन। व्यत्ययो बहुलम् एकं सूत्रम् अस्ति, तद् अग्रे पठ्यते विस्तरेण। समीचीनम्। अतः व्यत्ययेन प्रकृते जस् इति प्रत्ययः पञ्चम्यर्थे अस्ति सूत्रे। नाम अस्ति प्रथमा, परन्तु अर्थः पञ्चम्याः अस्ति। नाम बहुलवत् एव भवति एषः अपि व्यत्ययः।
अतः एतदेव व्याख्यानम् उत्तममस्ति। बालमनोरमाकारस्य वाक्ये अहं तु दोषं पश्यामि मान्यः। यत् अत्र समाहारद्वन्द्वः स्वीकृतः तर्हि ह्रस्वनपुंसकप्रातिपदिकस्य इत्यनेन ह्रस्वः उकारः स्यात्। तथा चेत् पृ सृलुनः इति रूपं स्यात्। हा, यदि सः एवं वदेत्, बालमनोरमाकारः एवम् अत्र समर्थनं कर्तुं शक्नोति आत्मनः किं, यत् समाहारद्वन्द्वः अस्ति चेदपि ह्रस्वनपुंसकप्रातिपदिकस्य इति अत्र आर्षत्वात् न प्रवर्तते। तर्हि एकं व्याख्यानम् इदं करणीयं भविष्यति, अपरमपि अस्ति। अपरं व्याख्यानं किं करणीयं भविष्यति, यत् तत्र समाहारे तु एकवचनमेव भवति खलु, पृसुल्वः इति बहुवचनं कथं श्रूयते। तर्हि आर्षत्वादेव प्रकृते बहुवचनता अपि वक्तव्या भविष्यति। एवं व्याख्यानं करणीयम्। अथवा एकं व्याख्यानम् इतोपि करणीयं किं, प्रकृते पृसृलु एतेषां समाहारे सत्यपि पुल्लिङ्गता अस्ति, अतः बहुवचनं भवति इति वक्तव्यम्। अथ एतादृश सुदीर्घव्याख्यानापेक्षया अथवा तु एषः एवं वदेत्, किं वदेत्, पृसृलु इति इतरेतरयोगद्वन्द्वे सति प्रथमविभक्ते बहुवचनमेव अस्ति, यथा तत्त्वबोधिनीकारेण उक्तम् अस्ति, परन्तु तथा न। अतः अतः बालमनोरमाकारस्य एतां पङ्क्तिं यदि स्वीकुर्मः, अत्र बहुविधं सुदीर्घं व्याख्यानं करणीयं भवति। तदपेक्षया तत्त्वबोधिनीकारेण उत्तमः एव उपायः अत्र बोधितः अस्ति, तस्यैव आश्रयणं करणीयं भवेत् इति मम मतिः। यदि महान् विषयः नास्ति एषः, अत्र बहु किमपि चिन्तां स्वीकृत्य एतद्विना अग्रे कार्यमेव न चलिष्यति इति नास्ति, परन्तु अस्तु, वयं व्याकरणं यदा पठामः तस्मिन् समये वयं वैयाकरणः स्मः, अतः सर्वात्मना तत्र प्रयोगसाधुत्वचिन्तनं करणीयं, ऋषेः प्रयोगविषये चिन्तनीयं। तेनैव अस्माकं प्रयोगाणां परिशीलनविषये मन्दं मन्दं सामर्थ्यं जायते। समीचीनम्। अस्तु, ततः अग्रे हम्म, तर्हि नाम पृ सृ लु इति एतेभ्यः धातुभ्यः इति अर्थः आगच्छति यदा वयं पञ्चम्यन्तम् अत्र पञ्चम्यर्थे प्रथमां स्वीकुर्मः तदा, तस्मादित्युत्तरस्य इति परिभाषा उपतिष्ठते इति भावः। समभिहारे इति सप्तमी विभक्तेः एकवचनान्तम् अस्ति, उन् इति प्रथमाविभक्तेः एकवचनान्तम् अस्ति। धातोः प्रत्ययः परश्च एते अधिकाराः अत्र सम्पद्यन्ते। समीचीनम्। तर्हि प्रकृते विशेष नाम अर्थविषये एव विशेषः कश्चन इतोपि उच्यमानः अस्ति ग्रन्थकारेण। कः सः विशेषः इति चेत् समभिहारग्रहणेन साधुकारित्वं लक्ष्यते इति। नाम समभिहार शब्दस्य वस्तुतः बहवः अर्थाः भवन्ति, परन्तु प्रकृते समभिहारशब्दद्वारा साधुकारित्वं नाम सम्यक्तया करोति इति, साधुकारी साधु उत्तमं करोति यः सः साधुकारी भवति, तस्य भावः साधुकारित्वम् इति भवति। अतः साधुकारित्वार्थः अत्र लक्ष्यते। सम्यक्। ततः प्रवकः सरकः लवकः इत्यादीनि उदाहरणानि यानि सन्ति, तेषु उदाहरणेषु कथं साधुकारित्वं गम्यते इति वयं पश्यामः। आहत्य अर्थः धातोः सूत्रस्य अयं भवति, पृ धातोः सृ धातोः लु धातोः उन् प्रत्ययः भवति साधुकारि
त्वे गम्यमाने नाम यः कर्ता अस्ति कर्तरि एषः वुन् प्रत्ययः खलु। यः कर्ता अस्ति सः साधुकारी स्यात्, तस्मिन् साधुकारित्वं भवेत्। तत् कथं साधुकारित्वं भवेत् तत् वयम् इदानीम् उदाहरणेषु चर्चां करिष्यामः। तदा इतोपि एषः विषयः स्पष्टतां यास्यति। तर्हि पश्यन्तु, प्रावाकाः इत्यस्ति, साराकाः, लावाकाः। तर्हि प्र उपसर्गपूर्वकः, क्षन्तव्य, प्र उपसर्गः नास्ति, प्रू इति धातुरेव अस्ति। समीचीनम्। प्रूङ् धातुः भवति वस्तुतः गत्यर्थकः, ङित् भवति, ङकारस्य इत् संज्ञा भवति, प्रू इति अवशिष्यते। ततः वुन् प्रत्ययः भवति, वुनः उ अवशिष्यते, तस्य स्थाने अकादेशः क्रियते, प्रू अका। सार्वधातुकारधातुके इत्यनेन गुणः भवति प्रो अका। ततः एचो यवयवः इत्यनेन अवादेशः भवति प्रव अका प्रवका। ततः विभक्तिकार्ये कृते प्रवकः इति रूपं सिद्धं भवति। समीचीनम्। एवमेव सरकः, अत्र सृधातोः तर्हि प्रवकः गत्यर्थकः आसीत् खलु। नाम साधुरीत्या गमनं करोति, गतिं करोति यः, सः प्रवकः भवति। अपि च साधुकारित्वम् अत्र लक्ष्यते इति महाभाष्ये तथा उक्तमस्ति। अत्र पश्यन्तु भाष्ये, लक्ष्यते इति नाम साधुकारित्वं लक्ष्यते, अग्रे कथयति व्याख्याता, एतच्च भाष्ये स्पष्टम्। नाम भाष्ये तथा उक्तं वर्तते, अतः भाष्यस्य सिद्धान्तपरतया इव एषा पङ्क्तिः अत्र लिखिता वर्तते। नाम समविहारग्रहणेन साधुकारित्वं लक्ष्यते इति। समीचीनम्। ततः सरकः, सृगतौ, अत्रापि गत्यर्थकः एव धातुः अस्ति। उन्, तस्य अकादेशः सार्वधातुकारधातुः इत्यनेन धातोः गुणः सर अक सरक विभक्तिकार्यं कृतं चेत् सरकः इति सिद्धं भवति। ततः लवकः, लूञ् छेदने ञकारस्य इति संज्ञा भवति, लू अवशिष्यते, लू उन्, उनः उ इति अवशिष्यते, तस्य अकादेशः लू आका, धातोः गुणः सार्वधातुकारधातुः इत्यनेन गुणः भवति, अवादेशः भवति लव अक लवक। ततः विभक्ति कार्य कृते नाम सुप्रत्ययस्य स्थाने विसर्गादि, सॉरी, क्षन्तव्य, हाँ, विभक्ति कार्यं तदेव, सुऋत्वं विसर्ग इत्यादिकं तद्लवकः नाम साधुरूपेण यः छेदनं करोति, कर्तनं करोति लुञ्छेदने, सः लवकः भवति इति अस्ति एतत् सूत्रगतः विशेषः मान्यः। स्पष्टं चेत् अग्रे गच्छामः। न न, अत्र साधुकारित्वं किम् आचार्य? प्रवकः, सरकः, तदेव साधुकारी शब्दस्य, साधुकारिन् इति शब्दः भवति, तस्य शब्दस्य अर्थः अत्र आदौ ग्राह्यः। साधु करोति इति साधुकारी, सम्यक् करोति। साधु नाम सम्यक् उत्तमरीत्या, तत्र अस्तु। असाधुत्वं नास्ति, दुष्टता नास्ति, अथवा नाम किमपि असमीचीनत्वं नास्ति, तथा रीत्या करोति। न अतः न, अस्य अन्वयः प्रवकः इत्यत्र कथं भवति? तदेव पुरुगतौ इति धातुः अस्ति खलु। पुरुगतौ इति धातुः अस्ति गत्यर्थकः, तस्मात् पुन् प्रत्ययः कर्तृर्थे विहितः वर्तते। तर्हि कर्ता अत्र कस्याः क्रियायाः कर्ता भविष्यति? गतिक्रियायाः कर्ता भविष्यति। नाम यः कोऽपि जनः यः साधुरूपेण काञ्चित् गतिं करोति, यथा भवान् अस्ति, भवान् सम्यक्तया पठनरूपिणीं गतिं करोति, तर्हि भवान् अपि प्रवकः भवितुम् अर्हति। यदि अहं सम्यक्तया पाठयामि तर्हि अहमपि प्रवकः भवितुम् अर्हामि। अस्तु आचार्य, इदानीम् अवगतम्। अवगतं खलु। एवमेव अन्येषु अपि उदाहरणेषु अत्र अवगन्तव्यम्, क्षन्तव्यम्। अपि च कदाचित् कोशेषु कस्मिंश्चित् विशिष्टार्थे एषः शब्दः प्रयुक्तः वा इति द्रष्टव्यम्।
अत्र पश्यामि अहम् एतं शब्दं वाचस्पत्याख्ये कोशे पृगतौ साधुकारित्वे द्योतेउन् भूयो गतियुते तत्र साधुकारिणि तत्त्वबोधिनी तदेव यः विचारः यः अर्थः अस्माभिः विचारितः स एव अर्थः अस्ति विशेषेण कस्मैचित् एष शब्दः प्रयुक्तः इति नास्ति नाम यः कोऽपि उत्तमरीत्या गतिं करोति सः प्रावाकः इति भवति इति भावः तदनन्तरम् अत्र अग्रिमं रूपं भवति क्षन्तव्यम् अत्र अग्रिमं सूत्रं प्रति अधुना गच्छामः मन्ये एतत् सूत्रगतः विचारः भवतां स्पष्टः स्यात् अग्रे सूत्रमस्ति आशिषि च इति अत्र सूत्रे द्वे पदे स्तः आशिषि इति एकं पदं भवति च इति च अपरं पदं भवति च इति अव्ययपदं भवति आम् हा अत्र तर्हि किमपि नास्ति तदेव पृसृल्वः समविहारे मुन् इति सूत्रात् मुन् इति अनुवर्तते अपि च प्रत्ययः परश्च धातोः एते अधिकाराः अत्र लभ्यन्ते सूत्रस्य अर्थं पश्यन्तु आशीर् विषयार्थवृत्तेः वुन् स्यात् कर्तरि नाम आशीः इति विषयः नाम आशीर्वादस्य विषयः आशिषः विषयः आशीर्विषयः आशीर्विषयस्य अर्थः आशीर्विषयार्थः आशीर्विषयार्थवृत्तिः यस्य धातोः सः धातुः आशीर्विषयार्थवृत्तिः धातुः तस्मात् तादृशात् धातोः यः धातुः आशीर्विषयार्थवृत्तिः भवति किमपि नास्ति विशिष्ट शैल्या उक्तम् अस्ति वस्तुतः अत्र तु अर्थः सरलार्थः एष एव अस्ति नाम यः धातुः आशीर्वादार्थे प्रयुज्यते तस्मात् तावदेव वुन् स्यात् वुन् इति प्रत्ययः भवति कदा कर्तरि कर्त्रर्थे गम्यमाने इति समीचीनम् तर्हि उदाहरणं पश्यन्तु जीवतात् इति अर्थे जीवकः इति रूपं सिद्धं भवति सर्वेऽपि धातवः आशीर्वादार्थे प्रयोक्तुं शक्यन्ते कस्मिंश्चित् लकारविशेषे सः लकारः लोट् अपि भवति आशीर्लिङ्ग् अपि भवति लोटि तत्र विशेषेण आशीर्वादार्थे तातङ् आदेशः क्रियते तुह्योः स्थाने सूत्रमस्ति तुह्योस्तातङ् आशिष्यन्यतरस्यां कदाचित् श्रुतं स्यात् भवद्भिः अतः जीवतात् नाम कस्यचित् कृते आशीर्वादः दीयते अत्र अथवा आशीर्वादः अत्र दीयमानः अस्ति जीवतात् तर्हि एतादृश आशीर्वादार्थे जीवधातोः वुन् प्रत्ययः भवति इति भावः अतः जीव वु स्थाने अकादेशः भवति जीव अक मेलयामः चेत् जीवक ततः सुप्रत्ययः ऋतुविसर्गादिकं कृत्वा जीवकः इति रूपं सिद्धं भवति समीचीनम् एवमेव नन्दतात नन्द नाम तर्हि जीवकः कोऽर्थः नाम भवान् जीवतु वयम् आशीर्वादं दद्मः खलु शतं जीव नाम शतं वर्षाणि यावत् सम्यक्तया जीवनं कुरु नन्दतात इत्यर्थः नन्दतात एतदपि लोटः एव प्रयोगः अस्ति आशीर्वादार्थे नाम रूपं तु नन्दतात इति न साधनीयं परन्तु अस्मिन् अर्थे नन्दकः इति प्रयोगः भवति इति भावः तर्हि
नदी इति धातु भवति टु नदी समृद्धौ। इति त्वा तत्र नुमागमः भवति। नन्द इति जायते नुमागमे सति, तस्मात् ऊन् भवति, पुनः भू अवशिष्यते, तर्हि नन्द अक नन्दक मेलनेन नन्दकः इति प्रयोगः सिद्धः भवति। अग्रे कथयति आशीः प्रयोक्तुर्धर्मः, नाम आशीर्वादः यः अस्ति सः प्रयोक्तुः धर्मः अस्ति। नाम यः आशीर्वचनस्य प्रयोगं करोति, यथा पिता अस्ति, पिता पुत्रस्य कृते आशीर्वादं ददाति, तर्हि प्रयोक्ता पिता अस्ति, तस्य धर्मः भवति, नाम तस्य कार्यं भवति तत्। एतदेव इतोपि स्पष्टीकुर्वन् कथयति आशासितुः पित्रादेः इयमुक्तिः, नाम आशासनं यः करोति, नाम आशीर्वादं यः करोति, हम्म, पित्रादिः पिता माता पितामहः इत्यादयः ये सन्ति, तेषाम् एषा उक्तिः भवति का, जीवकः जीवकः नन्दकः, भवान् नन्दकः भवतु इति, अथवा भवान् नन्दकः भवान् जीवकः, तेषाम् एषा उक्तिः भवति इति भावः। स्पष्टं मान्यः? आमाचार्य। आम्। सम्यक्। अ, ततः अग्रे ग्रन्थकारः कथयति इति तृतीयाध्यायस्य प्रथमः पादः, अर्थात् एतावता अस्माभिः कृदन्तप्रपञ्चे यत्र चत्वारः पादाः सन्ति, अर्थात् समग्रः अपि तृतीयाध्यायः भवति खलु कृत्सम्बद्धः, तत्र केवलः प्रथमः पादः पठितः अस्ति। अत्र इतोपि त्रयः पादाः अवशिष्टाः सन्ति। अर्थात् चतुर्थः भागः एव अस्माभिः एतावता कृदन्तानां पठितः अस्ति मान्यः। अ, इदानीम् अत्र अहम् अद्यतनपाठम् अत्रैव उपसंहरामि। मया अस्याः कक्षायाः विषये किञ्चित् अनौपचारिकचर्चा भवद्भ्यां सह करणीया अस्ति, तद् मङ्गलाचरणानन्तरं कुर्मः। ॐ विश्वानि देव सवितर्तुरितानि परासुव यद्भद्रं तन्न आसुव। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहरदिवन्तौ ष्टूयमानोऽप्यगुणो विभुर्विजयते तराम्। पूर्वार्धे कथितास्तुर्य पञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः, अत एव तृतीयाध्यायस्य प्रथमः पादः सम्पन्नः। त्रयः पादाः इतोपि सन्ति। नमः नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य एषा पूर्वकृदन्तप्रकरणस्य एषा एकविंशी कक्षा अथवा एकविंशः एष पाठः सम्पन्नतां गतः मान्यः। नमः सर्वेभ्यः भवद्भ्यः।